इंद्रो वृद्धस्रवा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु त्रिखदस्मामरुतः वृष्णिमातरः सुभञ्जावानो विदधे कुजगमयः अग्निर्जिह्वामनवः सूरचक्षसो विश्वेनो देवा अवसागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गस्पृष्टवागोसस्तनोभिर्व्यसीमहि देवहितं यदायुः शतमिन्नु शरदो अन्ति देवा यत्रा न शकराजरसन्तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मधियारिरीखतार्युर्गन्तो अदितिर्योरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिवञ्जना अदितिर्जातादितिर्जने त्वं द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः गुरुव्रजाभ्यो भयन्नः वसुभ्यः विश्वानि देव सवितुर्दूरितानि परासुवः तद्वज्रान् तन्नयासुवः आरम्भे कर्म निर्विघ्नाः स्वस्ति श्रीमन्महागणाधिपतये नमो नमः पुण्यं पुण्याहं दीर्घम् आयुरस्ति भवन्तो ब्रुवन्तो तेनायु प्रमाणेन पुण्यं पुण्याहं दीर्घम् आयुर्